गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम्। गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम्। नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम्। सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम्। सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम्। विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम्। आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम्। कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम्। गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः। इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयते तराम्। गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम्। गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम्। नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम्। सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम्। सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम्। विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं
वल्लभप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः। इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम्। गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः। इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम्।
गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम् गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं
प्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम् गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम्
गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम् गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं
वल्लभप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम् गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम् गुणातीतं
गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयते तराम्। गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं
गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम् गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम् गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं
भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम् गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम्
विश्वरूपं संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः। इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम्। गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः। इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम्। गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे
गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम् कमलारसाभीष्टं कृष्णात्मनं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिम् गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्यामनन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम् गुणातीतं परब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिम् गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिम् नानाजन्मकृतं पापं दहेत्तूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिम् सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिम् सुरूपं स्वस्तिकासीनं सुवासाग्रं कृतेक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिम् विश्वरूपं प्रजाधीशं पल्लवी पल्लवप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराधीसकृत
संभारं भोजनं महेन्द्र मदहन्तारं वन्दे गोवर्धनं गिरिम्।